तमक्षरं ब्रह्म परं पवित्रं गुहाशयं सम्यगुषन्ति विप्राः सश्रेयसा चाभ्युदयेन चैव सम्यक् प्रयुक्तः पुरुषं युनक्ति। नमो नमः। स्वागतं प्रिय छात्राः। अस्यां कक्षायां वयं षष्ठकक्षायाः दीपकम् इति संस्कृतपाठ्यपुस्तकस्य प्रथमं पाठं पश्यामः। अस्य पाठस्य नाम वयं वर्णमालां पठामः इति। किं भवन्तः जानन्ति संस्कृतस्य वर्णमाला विश्वस्य सर्वोत्कृष्टा वैज्ञानिकरूपेण च व्यवस्थिता वर्णमाला अस्ति। तथा च भारतस्य अधिकांशाः भाषाः मूलतः संस्कृतस्य वर्णमालामनुसृत्य किञ्चित् परिवर्त्य च स्ववर्णमालां स्वीकृतवत्यः इति। अस्तु, सर्वप्रथमम् अधुना वर्णमालाम् उच्चारयामः। आगच्छन्तु, मया सह सर्वे उच्चारयामः। अ आ इ ई उ ऊ ऋ ऋ ल ए ऐ ओ औ क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ ण त थ द ध न प फ ब भ म य र ल व श ष स ह अं अः। संस्कृतस्य वर्णमाला मुख्यरूपेण द्विधा विभाजिता अस्ति। पूर्वं स्वराः, पश्चात् व्यञ्जनानि। यान् वर्णान् वयं स्वतन्त्ररूपेण उच्चारयितुं शक्नुमः ते वर्णाः स्वराः इत्युच्यन्ते। यथा अ आ इ ई उ ऊ ऋ ऋ ल ए ऐ ओ औ। पश्यन्तु, एषां वर्णानाम् उच्चारणे कस्यचिद् अन्यस्य वर्णस्य सहायता अपेक्षिता न भवति। तद्विपरीतं यानि व्यञ्जनानि सन्ति तेषाम् उच्चारणार्थं कस्यचित् स्वरस्य सहायता अवश्यम् अपेक्षिता भवति। यथा क ख ग घ ङ इत्यादिषु सर्वेषु व्यञ्जनेषु अत्र सावधानतया पश्यामश्चेत् अवगच्छामः यत् क इत्यत्र वस्तुतः द्वौ वर्णौ स्तः। क अ इति द्वौ। अत्र अकारं विना केवलं क इति मात्रस्य उच्चारणं स्पष्टतया न कर्तुं शक्नुमः। अस्वरस्य आहोस्वित् अन्यस्य कस्यापि स्वरस्य साहाय्येनैव ककारस्य उच्चारणं सम्भवति। यथा क का कि की कु कू कृ कृ क्ल के कै को कौ। क इत्येव मात्रं स्पष्टम् उच्चारयितुं न शक्नुमः। वर्णमालायां व्यञ्जनेषु सर्वत्र अकारः केवलम् उच्चारणार्थः एव भवति। एवमेव ख ग घ ङ इत्यादिषु सर्वेषु व्यञ्जनेष्वपि। अस्तु, वयं सम्यक्तया अवगतवन्तः खलु स्वराः नाम ते वर्णाः यान् एकाकिन अपि वयं स्वतन्त्ररूपेण स्पष्टतया उच्चारयितुं शक्नुमः। अस्तु, अधुना स्वराणां विषये जानीमः। स्वराणां मध्ये अपि द्वौ भेदौ भवतः। प्रथमं समानाक्षराणि, द्वितीयं सन्ध्यक्षराणि। ये सामान्याः स्वराः सन्ति ते समानाक्षराणि कथ्यन्ते। यथा अ आ इ ई उ ऊ ऋ ऋ ल।
ये च स्वराः द्वयोः स्वरयोः मेलनेन सम्भवन्ति ते सन्ध्यक्षराणि उच्यन्ते। यथा ए, ऐ, ओ, औ। अत्र अवर्णस्य च इवर्णस्य च मेलनेन ए वर्णः सम्भवति, तथा अवर्णस्य च ए वर्णस्य च मेलनेन ऐ वर्णः सम्भवति। अवर्णस्य च उ वर्णस्य च मेलनेन ओ वर्णः सम्भवति। अवर्णस्य च ओ वर्णस्य च मेलनेन औ वर्णः सम्भवति। अतः एते चत्वारः स्वराः ए, ऐ, ओ, औ सन्ध्यक्षराणि इति कथ्यन्ते। सामान्यव्यवहारे समानाक्षरस्वराणां द्वौ उपभेदौ दृश्येते, ह्रस्वः दीर्घः इति च। ये स्वराः अल्पकालेन उच्चारिताः भवन्ति ते ह्रस्वस्वराः इति कथ्यन्ते। अल्पकालः इत्युक्ते एकमात्रा कालः। तत्र ह्रस्वसमानाक्षरस्वराः सन्ति अ, इ, उ, ऋ, ल्। ये स्वराः लम्बमानकालेन उच्चारिताः भवन्ति ते दीर्घस्वराः इति उच्यन्ते। लम्बमानकालः इत्युक्ते द्विमात्रा कालः। तथा च दीर्घसमानाक्षरस्वराः सन्ति आ, ई, उ, ऋ। ल् वर्णस्य दीर्घ उपभेदः न भवति, यतो हि तस्य प्रयोगः लोके नास्ति। अधुना सन्ध्यक्षरस्वराणां विषये जानीमः। सामान्यव्यवहारे सन्ध्यक्षरस्वराणां तु दीर्घः एव उपभेदः भवति। सन्ध्यक्षरस्वराणां तु ह्रस्वः उपभेदः न भवति। यथा ए, ऐ, ओ, औ इत्येव। तदर्थम् ए, ऐ, ओ, औ इति संस्कृतभाषायां न भवति। अत्र ए, ऐ, ओ, औ इति दीर्घः एव भवति। अस्तु, अत्र पर्यन्तं स्वराणां विषये ज्ञातवन्तः। इतः अग्रे व्यञ्जनानां विषये ज्ञास्यामः। यथा पूर्वं वयं दृष्टवन्तः, ये वर्णाः स्वराणां साहाय्येन उच्चारिताः भवन्ति ते वर्णाः व्यञ्जनानि इत्युच्यन्ते। व्यञ्जनानां चत्वारः भेदाः सन्ति। प्रथमं स्पर्शाः, द्वितीयम् अन्तस्थाः, तृतीयम् ऊष्माणः, चतुर्थम् अयोगवाहाः च। व्यञ्जनेषु प्रथमं स्पर्शाः, यथा कवर्गः क, ख, ग, घ, ङ। चवर्गः च, छ, ज, झ, ञ। टवर्गः ट, ठ, ड, ढ, ण। तवर्गः त, थ, द, ध, न। पवर्गः प, फ, ब, भ, म। आहत्य पञ्चविंशतिः स्पर्शव्यञ्जनानि भवन्ति। स्पर्शव्यञ्जनवर्णाः स्वकीय उच्चारणस्थानानुसारेण पञ्चसु वर्गेषु विभक्ताः भवन्ति। उच्चारणस्थानानि कानि सन्ति इति अग्रे ज्ञास्यामः। व्यञ्जनेषु द्वितीयम् अन्तस्थाः। य, र, ल, व इति चत्वारि व्यञ्जनानि। अन्तस्थाः वर्णाः बहुत्र स्वरवर्णानां स्थाने जायन्ते। अतः एते अर्धस्वराः इत्यपि उच्यन्ते। व्यञ्जनेषु तृतीयम् ऊष्माणः। श, ष, स, ह इति चत्वारि व्यञ्जनानि। ऊष्मणां व्यञ्जनवर्णानाम् उच्चारणसमये मुखात् उष्णः वायुः निस्सरति।
व्यञ्जनेषु चतुर्थं द्वौ अयोगवाहौ अम् अह इति द्वे व्यञ्जने। अयोगवाहः नाम कश्चित् विशिष्टः व्यञ्जनवर्णः। यथा वयं पूर्वं दृष्टवन्तः यत् वर्णमालायां व्यञ्जनानाम् उच्चारणार्थं यः अकारः भवति स पश्चात् नियोज्यते, परन्तु तद्विपरीतम् अत्र अयोगवाहयोः उच्चारणार्थं यः अकारः अस्ति स पूर्वं नियोज्यते। यथा अम् इत्यत्र द्वौ वर्णौ स्तः, अ उम्, अत्र केवलम् इत्येव अनुस्वारः। तथैव अह् इत्यत्र द्वौ वर्णौ स्तः, अ ह, अत्रापि केवलं ह इत्येव नाम विसर्गः विसर्जनीयः वा। अस्तु छात्राः, आशां करोमि यद् अनया चर्चया वयं वर्णमालायाः विषये सम्यक् ज्ञातवन्तः। अधुनाहं स्ववाचा अत्रैव विरमामि। नमो नमः। धन्यवादाः। जयतु भारती, जयतु भारतम्।